Narayanyam, chapter 81. Snigdham mugdham satatamapitam lalayan satyabhamam yato bhuya saha khalutaya yadnyaseni vivaham partha prityai punarapi mana gastito hastipuryam shakraprastham puramapi vibho samvidhaya gato bhuhu भद्रां भद्रां भवदवरजां कौरवेणार्थ्यमानां त्वद्वाचातामहृतकुहनामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रोडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगम खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहिषे मित्रविन्दामवन्तीम् सत्यां गत्वा पुनरुदवहो नग्निजनन्दनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरथ ते देवसन्तर्दनाद्याः तत्सोदर्यां वरद भवत सापि पैतृष्वसेयी पार्थाद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्षं चित्वा शफरमवृथा लक्ष्मणामर्द्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये श्रुत्रोत्रत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृता यातं पक्षिप्रवरम् अधिरूढस्त्वमगमो वहन्नङ्के भामाम् उपवनमिवारातिभवनं विभिन्दन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरता शोणितपुरम् मुरस्त्वां पञ्चास्यो जलधिवनमध्यात् उदपतत् सचक्रे चक्रेण प्रदलितशिरा मंक्षु भवता चतुर्दन्तैर्दन्ता वलपतिभिरिन्धानसमरं रथाङ्केन चित्वा नरकमकरो स्तीर्णनरकम् स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिघयिथ नागान्निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिं च विपुलम् भौमापारतकुण्डलं तत् अदिते दार्तुं प्रयातो दिवं शक्राद्यैर्महितसमं दयितया दुस्तिषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमद्ददोष ईदृश इति व्याख्यातुमेवाकृताः कल्पद्रुं सत्यभामा भवनभुवि सृजन् द्रष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लालयन् केलिभेदैः आश्चर्यानारदालोकितविविधगतिस्तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश तनयान् पाहि वातालयेश नारायण अखिलगुरो भगवन्नमस्ते।